कनकगिरि धन्व महिषि कल्पद्रुम बद्ध सख्य कर कमला कलिकालोत्थ भयग्नि कलयतु मामाशु सत्कलावन्तम् येन शिशु चपल नयनाम् येन संघाख्य तूलवातूलाम् येधितनत जनधिषणाम् ये जतनेज प्रभुं नुमो ललिताम् ईक्षित्वाकाशादिं व्याकुरुते नामरूपतः सूक्ष्मान् जीवात्मना प्रविशति सत्पदवाच्यां नमामि ललितां ताम् ललनामोगनिवारकपदनमनम् लालिताम् महेशेन ललिततरकवनदात्री ज्ञानैकाभ्याम् भजे जगज्जननी जपरताना माया मातत्वनिश्चयम् जगतः उत्पाद्यतान् विमुक्तान् करोत्यरम् या भजामि ललिताम् ताम् हतभण्डमुख्यदनुजा हरिणाङ्कशिरो विभूषणा ललिता हसितजितकुन्दकुसुमा हरतान् शीघ्रम् मदीय भवतापम् श्रमोचित प्रवणान् संतनुते या कृपया सच्चिद्रूपां नमामि साष्टाङ्गम् कनक तृण तुल्य धिषणां कलयति लुब्धोऽपि यत्पदा सक्तक कञ्जमवादिमभिनुतां कलये हृदि कार्मुकी कृते क्षुमकम् हन्त्रीं समस्त विपदां गन्त्रीं कलहं सबद्भजे हृदये मन्त्रीयन्मन्त्रेण हि किं त्रीणपि काङ्क्षते नरो लोकान् लक्षणया श्रुतिबोध्या ललन्तिका भासमाननिटिलकटी लावण्यवारिराशिर्ललिता मम हृदय कमलमाविशतु गुरुरपि यत्पादभक्तवाग्भङ्गम् क्रीकार पञ्चरशु किम् क्रीप्राप्त्यै नौमिताम् अधर्मेषु सरसमृदु मधुर कविता सरिदिव किमभूभृदो मुखात् प्रसरे सकृतमि यत्पदनम् दुःसा ललिता भवतु भव्यनिवधाय ¶¶
कल्पद्रुवन विहारम कम्रस्मित वशित काम परिपंथी कल्लोलाहं कृतिधर कविता प्रदमाश्रये महत् किमपि लब्धायां गृहिणी त्वे लुब्ध प्रवरोऽपि सर्वदा तृत्वम् अलभतताम् ललिताम्बाम् लब्धुम् प्रणमामि नैजमेव सुखम् श्रीकारराजहंसः सततम् रमताम् मदीय चित्ताब्जे चिदचिद्दुग्ध कृपीते तेनैवाहम् विवेचयामि शिवे पञ्चदशी मन्वक्षर घटितमिदम् देशिकेन्द्र करुणातः स्तोत्रम् श्री ललिताम्बा कटाक्षलब्ध्यै